ॐ नवर्णमन्त्र ॐ अयं ह्रीं क्लीं ह्रीं ह्रीं क्लीं नमः। अयं ह्रीं क्लीं चामुण्डावित् उत्कीर्णमन्त्रः। ॐ श्रीं क्लीं ह्रीं चण्डिके उत्कीर्णं कुरु कुरु स्वाहा सापोद्धार। ह्रीं इत्यासन्य ओम नमः चण्डिकाय नमः इति प्रणम्य ह्रौं ह्रौं ह्रीं श्रीं श्रीं ह्रीं शूं अयं ग्रूं ह्रीं क्लीं ह्रौं ग्लौं ग्लौं क्लीं श्रीं ह्रीं ह्रीं हुं हसौ क्लीं रां श्रीं ह्रीं क्लीं अयं क्लीं सौं क्लीं ह्रीं क्लीं ॐ ॐ स्वाहा ॐ क्लोः क्लीं हस फट् बोष स्वाहा ॐ ॐ ॐ हौं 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 ह्रौं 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 हुं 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 स्वाहा हुं ह्रीं ह्रीं ह्रौं ॐ क्लोः स्वाहा ॐ ह्रीं हुं स्वाहा ॐ नमः शिवाय स्वाहा अथवा ॐ ह्रीं क्लीं श्रीं क्लीं क्लीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा। ॐ नमः चण्डिकाय अर्घ्यस्तोत्रम्। ॐ नमः चण्डिकाय नमः। जयो तुं देवी चामुण्डे जयो भूतावसारिणी जय सर्वती देवी कालरात्रि नमस्ते। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा शिवा क्षमाधात्री स्वाहा सुधा नमस्ते। मधुकरी पीतंसी पीडाचे वरदे नमो रूपं देहि जयं देहि जशो देहि दिशो जहि। महिषासुरनिनाशि पीडाचे वरदे नमः रूपं देहि जयं देहि जशो देहि दिशो जहि। धनुरतिपति देवी धर्म कामार्थदायिनी रूपं देहि जयं देहि जशो देहि दिशो जहि। रक्तबीजपति देवी सन्निमूल विनाशिनी रूपं देहि जयं देहि जशो देहि दिशो जहि। स्मसुमनिनाशि त्रिलोकेश्वरी नमः रूपं देहि जयं देहि जशो देहि दिशो जहि। वनितांगी जुये देवी सर्व सौभाग्यदायिनी रूपं देहि जयं देहि जशो देहि दिशो जहि। अचिंत रूपचरिते सर्वशत्रु विनाशिनी रूपं देहि जयं देहि जशो देहि दिशो जहि। नतेभ्यो सर्वदा भक्ति सापन धूत्यापहे रूपं देहि जयं देहि जशो देहि दिशो जहि। शुद्धो भक्तिपूर्वं त्वां व्याधि चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि जशो देहि दिशो जहि। चण्डिके शरणं युद्धे जयन्ति पावनाशिनी रूपं देहि जयं देहि जशो देहि दिशो जहि। भक्तिदानवद्दामो दत्तानन्द्यम्बिके रूपं देहि जयं देहि जशो देहि दिशो जहि। भर्जा मनोरमा देवी मनोवृत्तानुसारिणी रूपं देहि जयं देहि जशो देहि दिशो जहि। तारिणी दुर्संसारो सागरेषुतलभ्यवे रूपं देहि जयं देहि जशो देहि दिशो जहि। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठन् नरः सप्तशतीसाम्राज्यो वरमाप्नोति दुर्लभम्। ॐ इति अर्घ्यस्तोत्रम् अथो कीलकस्तव मार्कण्डेयोवाच विश्वत्यानिदेहाय त्रिवेदी दिवसकृषे श्रेयो प्राप्तिनिमित्ताय मनः नमः सोमारधारिणे। सर्वमेतत् बीजानीयान् मन्त्रापि कीलकं सोऽपि क्षीणवाप्नोति सदं जपतत्परः। सिद्धान्तुचातनादीनि कर्माणि सकलन्यपि एतेनोऽस्तुतां देवीं स्तोत्रवृन्देन भक्तिदः। नो मन्त्रो नौषधं तेषो नो किञ्चित् विविद्यते विनाजपेन सिद्धेषु सर्वोच्चाटनादिकं समग्र सामग्र्यपि शेषं चित् लोके इमाहरो कृत्वा निमन्त्रयामासो सर्वमेवमिदं शुभं। स्तोत्रं वै चण्डिकायस्तु तच्चोविद्धं चकारस स्वप्राप्नोति स्वपुण्यं तां यथा वह्निमन्त्रिणां सोऽपि क्षीणवाप्नोति सर्वमेवो न संशयः। कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहिता दराति प्रतिगृह्णाति नन्यति सा प्रसीदति। इत्थं कालेन रूपेण कीलेन महादेवेन कीलितं जो निष्किलां विधायन्यां चण्डी शबरि सदसो सुसिद्धो सगनो सूतो गन्धर्वो जाते ध्रुवं नो चैवापारवं तस्यो भयं कापि न जायते नाप्रीतो संजाति मृत्यु मोहमाप्नुयात्। ज्ञात्वा प्रारभे कुलपीठो ढकुर्वाणो विनश्यति ततो ज्ञातेवो सम्पूर्णमिदं प्रारभ्यते बुधैः। सौभाग्यादिशत् किञ्चित् दृश्यते ललाटने
तत्सर्वं स्तोत्रप्रसादेन तेन दिव्यंसदा शनिसुचर्पमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्यकैः भवत्येव भाग समग्रापि ततः प्रारभ्यतेव तत् ऐश्वर्यन्तर्प्रसादेन सौभाग्यरोगिमेषु चक्रोहानि पुरोमुख्य स्वीते स्थानु किञ्जनैः तनिकाङ्घ्रियनापि जोस्मरेत् रतं नरः रिद्ध्यं काममाप्नोति यधीति देवी शरावसेत् अग्रतो महादेवो पीठं कीलकवारणं निष्किलञ्च तथा कृत्वा प्रतिदिनं समाहिते ॐ कीलकस्तव ततो कवचं मार्कण्डेय उवाच ॐ जद्बुद्धं परमं लोके सर्वैख्याकरं नृणां दन्नो कैशाचिदख्यातं तन्मे ब्रूहि पितामह ब्रह्मोवाचो अस्ति गुरुतमं विप्रो सर्वभूतोपकारकं दिव्यस्तु कवचं श्रीनु तस्सुन्नवो महामने प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डीति चतुर्थकं पंचमं स्कन्धमाठेति षष्ठं कट्यानि तथा सप्तमं कालरात्रिति महागौरीति षष्ठमं नवमं सीतात्रिति नवदुर्गा प्रकटिता उतन्यतानि नामानि ब्रह्मण्यैवो महात्मना अग्निना दृढमानस्तु शक्रुमध्यागतारणे भीषणे दुर्गमे चैव उभयता शरणं गताः नो तेषां जायते किञ्चित् अशुभं रणसङ्कटे आपदनोपैसन्ति सुखदुःखभयङ्करीं जैस्तु भक्ताश्रिता नित्यं तेषां मृतिः प्रजायते प्रेतसंसार चामुण्डा वाराही महिषासना ऐन्द्रगजसमारूढा वैष्णवी गरुडासना नारसिंही महाबीजा शिवती महाबला माहेश्वरी विषारूढ़ा कौमारी श्रीवाहना ब्रह्मी हंससमारूढ़ा सो सर्वाभरणभूषिता लक्ष्मी पद्मासना देवी पद्मस्था हरिप्रिया श्रीधरा देवी ईश्वरी विश्ववाहना इतेता मातृ सर्वा संयोगो समन्विता नानाभरण सौबध्या नाना रत्नोपशोभिता शशेषो मूर्तिकी सर्वा दिव्यहारो परमृभि इंद्रनीलै महानीलै करुणराग शोभनै दर्शन्ति समाशोष दिव्याक्रूर समाकुला शङ्खं चगङ्गला शङ्क्ति हलन्सु मुसलाजं कीटकं तोमनं च परशुं पाशमेव सः कुण्ठायुधं च खड्गं च सङ्गायुधमृतं दैत्यानां दियनाशायो भक्तानां अभयासो धारणजुरानिथं देवानां च हिताय वै नमस्तेस्तु महारुद्रे महाघोरोपराक्रमे महाबले महोत्साय महाभयविनाशिनी त्रायमां देव्योस्प्रेक्ष्य शत्रूणां भयवर्धिनी प्रत्यां रक्षितु मामेन्द्री अग्निरजा अग्निदेवताः दक्षिणे चैव वाराही नैत्यां खड्गधारिणी प्रदिशां वारुणिरक्षत् वायुव्यां वायुदेवताः उदित्यां दिशि कौबेरी ऐशन्यां सुरधारिणी ऊर्ध्वे ब्राह्मी सोमां रक्षत् अधस्तात् वैष्णवी तथा एवं दशदिशो रक्षत् चामुण्डा सवाहना जया मामग्रज पातु विजया पातु वृषतो अजिता वा पार्श्वे तु दक्षिणे सा पराजिता शिखाम्ये ज्योतिनि रक्षत् उमा बुध्नी व्यवस्थिता मालाधारी ललाटेषु भ्रूमध्ये यशस्विनी नेत्रयोर्चिन्यत्रासु जमघण्टा तु पार्श्वके शङ्खिनी चक्षुर्मे मध्ये श्रोतयोर्द्वारवासिनी कपोलो कालिका रक्षत् कर्णमूलेषु शङ्करी नासिकाय सुगन्धासु उदरस्थेषु सर्चिका अधेशामिता जैवो दिवायान्तो सरस्वती दन्तान् रक्षिवी कौमारी कंठमध्ये तु चण्डिका घटिकां त्रिघण्टासु महामासु तालुके कामिख्या श्रीभुगं रक्षत् वासं मे सर्वमङ्गला दीवायां भद्रकालीषु पृष्ठपृष्ठे धनुर्धरी नीलविभा महिष्कण्ठे नलिका नलकूबरी खड्गधारिण्यहौ स्कन्धौ बाहु मे बृहधारिणी अशैर्जिन्दिनी रक्षत् चामुण्डी सदा नखान् सुरेश्वरी रक्षत् कुक्षौ रक्षन् नरेश्वरी स्तनौ रक्षन् महादेवी मनो शोकविनाशिनी हृदये ललिका देवी उदरे सुरधारिणी नाभुशोकां रक्षत् गुज्जं गुजेश्वरी तथा मेन्दं रक्षतु दुर्गन्धा पावम्य गुजवासिनी कत्यां भगवती रक्षत् पूर्वमे घनवाहना जङ्गे महाबला रक्षत् जानु मार्गनायिका गुलफयोर्नारसिंहीषु पार्वशीषु कौशिकी पाराङ्गुली श्रीधरीषु तलं पातालवासिनी नखान् दंष्ट्राकरालीषु केशन्मे उदकेशिनी रोमकूपानि कौमारी तसं योगेश्वरी तथा तक्तं मांसं वशां मज्जामंसि वेदुंचो पार्वती अष्टानि कालरात्रिषु पीतुंचो मुकुटेश्वरी पद्मावती पद्मकोश कक्षेषु रामनिशला ज्वालामुखी नखज्वाला विहञ्जा सर्वशनिषु
शुक्रम ब्रह्माणि में रेखित छायांग सत्येश्वरी तथा अहंकार मनोबुद्धि रेखे में धर्मधारिणी प्राणापानो तथा व्यान उदानांचो समानकम वज्रस्ताटु में रेखित प्राणान कल्याण शोभना दशि रूपेषु गंधेषु शब्देश्वरेषु योगिनी सप्तम रसमत्यैवो रेखे नारायणी सदा आयु रखितु वाराहि धर्मं रक्षतु वैष्णवी दशो कीर्तिंचोल्यस्मिंचो सदा रेखतु वैष्णवी गोत्रविंदान में रेखित प्रसून रेखेषु संधिका पुत्रान रेखेत महालक्ष्मी भरजान रेखेतु भैरवी धनेश्वरी धर्म रेखेत कौमारी कन्याकाम तथा मार्गं खेमकरी रेखेत विजया सर्वतोषिता रख्याहीनंचो जगस्थानं वरिष्ठं कवचेन तो तत्सर्वं रक्षमे देवी दुर्गे दुर्गापहारिणी सर्वरेख्याकरं पुण्यं कवचं सर्वदा जपेत् इदं रेशं विप्रसे भक्त्या तवो मयोदितं दिव्यस्तु कवचनैवो अमरक्षीरतनुषुधि पारमेकं लोकस्येतु दरिशेषद्भमात्मनो कवचनावृतो नित्यं दत्तो दत्रावतिषते तत्तो तत्तर्शलाभो स्यात् विजया सर्वकालिका जं जं चिन्त्यते कामं तं तमाप्नोति लीलया परमेश्वर्यमतुलं प्राप्नोत्या विकलो पुमान् निर्भयो जाते मर्त्या संग्रामे स्वपराजिता तुल्यक्या भवेत् पूज्या कवचेनावृतो पुमान् इदं तु दिव्या कवचं देवानामपि दुर्लभं जो पठेत् प्रसु नित्यं त्रिसंध्यां सद्यान्वितो देवी वैशा भवत्येषु त्रैलोक्येषु अपराजिता जीवेत् वर्षितं सहस्रम् अपमृत्यु विवर्जितः नैसन्ति व्याधो सर्वे लूटा स्त्रीपूटकादयो स्थावरं जङ्गमं वापि कृत्रिमं वापि दर्विषम् अविचाराणि भूतानि सर्वाणि मनजन्त्राणि भूतले भूसरा केसरा शैवो कुलजासो परेशजाः साजा कुलिका नागा दाकिनी शाकिनी तथा अंतरिक्षचरा घोरा दाकिन्यभ्यो महारवा ग्रभूत विशासांचो दैक्षो गंधर्वदैकसा ब्रह्मदैकसु वेताला कुष्मंदा भिरवादयः नैसन्ति दर्शनत्तेषु कविजनाभ्यो हि मनोन्नति भवेत्याज्ञो तेजो वृद्धि परा भवेत् दशो वृद्धि भवेत् पुंसां कीर्ति वृद्धि जायते तस्मात् जपे सदा भक्त्या कवचं कामदमुने जपेत् समृद्धिं चन्दिं क्रीत्वा कवचमादित निर्विघ्नेन समेत सिद्धि चंदी वसुं भवा जावत् भूनलं धत्ते सशिर वनकाननं जावती सिद्धि मेदिन्या जपकर्तुर्हि सन्तुति ध्यान्ते परमस्थानं दक्षुरेऽपि दुर्लभं सम्प्राप्ति मनुष्येषु महामाया प्रसारतो तत्र गच्छति भक्तोषु पुनरागमनं नहि लभते परमं स्थानं शिवेनो समतां व्रजेत् श्री ओम हरिहर ब्रह्म विनिष्टं दिव्या कवच समाप्तम् ओम ऐं ह्रीं क्लीं चामुण्डा अथो रात्रि सुक्तम् ओम रात्रि व्याख्याताति पुरुत्रादि व्याख्यभि विश्वादि स्यो अधीता और ब्रप्या अमृता निर्वितो दिव्यवतः ज्योतिषा वारते तमः नीरससार्मर्षितो ससं दिव्यायति आपी दुहासिते तमः सा नो अज्योतिषावयनीते जावनं विक्ष्मैः वृक्षेण वसतिं वयः निग्रामासो विखिन्तो निपद्यन्तो निपक्षिणः निश्यना च दर्शिनः जावया वृक्षं जबस्तेन मुर्मि तथा नो सुतरां भवो उपामापि सतवो कृष्णव्यक्तमस्थितः उषोदीन्यवजातयो उपति इवाकारं वृणीषो द्वितरदिवः रात्रिस्तोमो दिवसे ये रात्रिसुक्तम् ओम रात्रिं प्रपद्ये पुनर्भुं मयो भुं कन्यां शिखण्डिनीं पाशस्तां युवतीं कुमारीं मादित्योऽस्ति जगसेवान्तो प्राणाय सोमो गन्धाया पुष्णेयाय मुनुनुज्ञा पृथिवी शरीरं ऋषारिणास् प्रथमचरीशो ब्रह्मऋषिर्महाकाली देवता गादिसन्दः नन्दाशक्तिः रक्तदण्डिकाबीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं महाकाली श्रीमहाकाली प्रीत्यर्थं प्रथमचर्य विनियोग ध्यानम् ओम खड्गं चक्रगदीषु चापपरिघान् शूलं भूषन्दिं शिरः शङ्खं सन्गतिं करश्रीनयनां सर्वङ्गभूषाभृतां जामसुशयिते हरौ कमलजो हन्तु मधुं कैचवं नीलस्मज्जुतिमाशु पादशकां सेव्ये महाकालिकां मध्यमचर्येषु विष्णुऋषि महालक्ष्मीर्देवताः उष्णिकछन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्तं यजुर्वेदस्वरूपं
माँ लक्ष्मी प्रीत्यर्थे मध्यमचर्येषु विनियोगः ध्यानम्। ॐ ऐख्यस्रक् परशुङ्गरेषु कूलिसं पद्मं धनुकुञ्जिकां दन्दो दन्दं सतीमसिञ्चोत्तरमजलदं घण्टां पुराभाजनं शूलङ्पा सुदर्शने नोदरतिं हस्ते प्रसन्नाननां सेवे शैरिवमर्दिनीमिहो महालक्ष्मीं सरोजशिताम्। उत्तरचरेषु रुद्रेषु मा सरस्वती देवताः अनुसुप्छन्दः भीमाशक्तिः ब्राह्मणी बीजं सुरसत्तं सावीरस्वरूपं मा सरस्वती पितर्षु उच्यते विनियोगः ध्यानम्। घण्टाशूलहरणान् सङ्गमूशले चक्रं धनुषाकां हस्ताब्जै धरतीं घनन्तवीरशशीतांशु तुल्यप्रभां गौरीदेयसम्भवां त्रिजगता आधारभूतां मा पूर्वामत् सरस्वती मनुशुम्भा मने सर्वभूतेषु शुम्भा दैत्यादिनम्। ॐ नारायणो नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं चैव ततो जयमुदीरयेत्। इसी संधि प्रथमाध्याय। ओं नमः संध्याकाय नमः। प्रथमाध्याय नमस्कार मार्कण्डेय उवाच। ॐ सावरणी सूर्यतनया जोमन्युकलितस्तमो निशामयुतल्पत्तिं विशदाद्गरतो मम मामायानुभावेन दधामनन्तराधिपो सौभो महाभागो सावनेश्वरवे स्वारोचि अंतरे पूर्वं चरिवं सर्वं सुरथो नामो राजाव संस्थितिमण्डले तेजपालयत सैन्य प्रजा पुत्राणि पुरुषान् बहुभु सर्वो भूपा कोलाभिरं शिनसथा तैषोतैर्बुद्ध्यनमतिप्रजन्निन न्यूनेऽपि सोतैर्युद्ध्य कोलाभिरं सुविर्जतः ततो सोपुरमात्वनिधियसाधिपो भवत् आक्रान्ता सो महाभागैः शैशदा प्रबलादिभिः आमातैः बलिभिः दुष्टैः दुर्बलैः दुरात्मभिः कोशोपलं चापरितं तत्रापि सोपुरे ततः ततो मृगव्याजेन हृदयहम्य सो भूपति एकाघरमो घनं वनं सो तत्र संवदाखि दीर्घमेधसो प्रशान्तप्रसाकृतं मुनिशक्योपशोभितं तस्थौ किञ्चित् स्वकालं मुनिनाथेन सकृतः दिशो जीविचरन् तस्मिन् मुनिवराश्रमे सोचिन्त्यतरा तत्र मोटाग्रचेतनः मत्पूर्वै पालितं पूर्वं मया हीनं पुनहितत् मद्भीतै धर्मतो पाल्यते नो वा मोजान प्रदानेषु मे सुरस्ति सरामदः ममो जीवसञ्जातो तान् भोगान् अनुपलिश्यते जे ममावता नित्यं प्रसादधनभोजने अनुवृतं ध्रुवं त्यज्यो कुर्वन्त्यन्या महिवृता असम्याज्ञशीलेशै कुर्वभिः सदं वयं सञ्जीविषोऽति दुःखेन क्षङ्कोशो गमिष्यति इति चान्यजसरदं चिन्तयामास पार्थिवो तत्र व्यवसमभ्यासविस्मेकं प्रदर्शः लोपृशेन कष्टं वो हा हेतु हा चागमने अत्र कः सशोकैव कस्मात् त्वं ध्रुवना इव उल्लेख्यसे इत्याख्यनवजसेषु भूपते प्रयोजनं प्रतिभासो स्वतं वैश्यः प्रश्यापनितो निपं वैश्युवाच समाधिनाम वैश्वमुत्पन्नो धनिनां कुले पुत्रदारिनिरक्तसु वनलोभान् सनादिभिः भीनञ्चो धनिदारे पुत्रैराधा मेदनं वनमभ्यागतो दुःखी निरसानुबन्धुभिः सोऽहं नो वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वदादञ्चोद्धाराणां चत्रो संस्थितः किनु तेषां वेखेम् अखेमं किं समृतां वदन्ति किनु मे समृता दुर्वृत्ता किन्नु मे सुता। राजोवाच जन्यस्तो वा लुब्धैः पुत्रदारैः निर्धनैः तेषु किं भवतो स्नेहबध्नाति मानसं। वैश्योवाच हेमेते तथा प्राहो भवान् किं अस्मद्गतं वचो किं करोमि नो बध्नाति नो निःसृतां मनः। जय सन्त्यजो प्रीतिस्नेहं धनुर्धार निराकृतः प्रीशोधनार्थं च हार्दि तेषैव मे मनः। किमेतन्नाव जानामि जानन्नपि महामते जत्प्रियं प्रवचनं चित्तं विघ्नेषु बन्धुषु तेषां कृते मीनि श्वासात् धर्मैश्वर्यो जाते करोमि किं जन्न मनसे स्वप्रीतिषु निष्ठुरं। मार्कण्डेयोवाच तरसौ सहितो विप्रो तं मुनिसंवसितौ समाधिर्नाम विश्वसौ शोषो पार्थिवभिषप्तमा कृत्वा तौ यथा न्यायं तथार्हो तेनो संविदं भूविष्टो कथा कश्चित् तक्रतु वैश्यः पार्थिवो। राजोवाचो भगवन्त्वामहं प्रसुम्यकमनसु तत् दुःखायो जन्मे मनसो स्वचित्ततां विना मम तं मम राज्येषु राज्यङ्गेषु खेसपि
जाटोपि यथा गेषु किमेतन् मुनिषतम अंशुनिषितपुत्रै दारे भीतै सदोधीता शोधनेषु सन्तक्ता तेषु हार्दितनाप्यति यमेवो तरांशो द्वाववितन्तदुःखितौ दृष्टोषे विविषये मवटाकृसमानसौ तत् किनेतन्महाभागो जन्मो ज्ञानमुपि मम शशो भवत्यरा विवेकानन्देषु मूर्ता अयं हि चामुण्डा श्रीशिरुवाच ज्ञानमस्ति ततो समस्तैषु जन्तुर्विभव्य गोचरे जन्तुर्विषयगोचरे विषयत्व महाभागो जाति चैव पृथक् पृथक् दिवाना प्राणो केचिद्यात्रा परे केचिदिवातरा रात्रौ प्राणिनस्तलदृश्य ज्ञानिनो मुनिजा सत्यं किन्तु तेन हि केवलं तरो हि ज्ञानिनो सर्वे पशुपक्षी मृगादयः ज्ञानं च तन्मनुष्याणां गत्यसां मृगपक्षिणां मनुष्याणां च गत्यसां तुल्यमनस्लोभया ज्ञानेऽपि सर्वैषत्यान् यन्वशावशासु कर्मोख्यात् तान्मोहात् विद्यानापीषुरा मानुषामानुजव्याघ्रौ साविलासा सुतान् प्रति लोभात् प्रतिपकाराय नन्येतो किन्नो पश्यसि तरापि मदागर्ते मोहगर्तेषु निपातिता महामाया प्रभावेन संसारस्थितिकारिणः तन्नात्र विष्णुकर्जो यो निद्रा जगत्पति महामाया हरे चैतन्यया सन्मोध्यते जगत् ज्ञानवाभिचेतांसि देवी भगवती सा बलादागसमोहाय महामाया प्रविशति तया विशिष्यते विश्वं जगति तच्चराचरं सैषा प्रसन्ना वरदा नीनां भवति मुक्तये सा विद्या परमा मुक्ते हेतुर्भूता सनातनी संसारबन्धहेतुश्च सर्वेश्वरेश्वरी राजोवाच भवन्काशा देवी महामायते भवान् ब्रवीति कथमुत्पन्ना सा कर्मशान्तो किन्निजा जस्वभावजा सा देवी तत्स्वरूपा तद्भवा तत्सर्वं सुजमिष्यामि ततो ब्रह्मविदाम्बरा ऋषिर्वाच नित्यैव सा जगन्मूर्तिः स्वया समिदं ततं तत्रापि तत्समुत्पत्तिर्बहुधा श्वेता मम देवानां कलशिदार्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते यो निद्रां जरा विष्णुर्जगति कर्णविकृति आश्रयोषिभत् कल्पन्ते भगवान् प्रभु तदा द्वावसौ चोग्रौ विख्यातो मधुगिदभौ विष्णुकर्णमद्भूतं हन्तुं ब्रह्मानुमुद्यतौ स्वनाभिकमले विष्णो स्थितो ब्रह्मा प्रजापति दृष्ट्वा तावसौ चोग्रौ प्रसन्तञ्चो जनार्दनं तुष्टावचो निद्रां तामेकाग्रहृदयस्थितो विबोधनार्थाय हरेर्नेत्रकृतालिधालयां विश्वसलिं जगद्धात्रिणी स्थितिसंहारकारिणी ब्रह्मोवाचो त्वं स्वाहा त्वं सुरा त्वं हि वसत्कारो सुरात्मिका चूरा तमखरे नित्या माता त्रिधा मातात्मिका स्थिता त्रिधा मात्रात्मिका स्थिता अधमात्रा स्थिता नित्यं जानसर्जा विशेषतः तमेव त्वं सावित्री त्वं देवी जननी पराः तयैवो धरते सर्वं तयि तत् सृजते जगत् त्वयि तत् पल्यति देवी तमसन्तेषु सर्वदा विशिष्टौ शिशिरूपासु त्वं स्थितिरूपा पालने तथा समिति रूपान्ते जगतोषु जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहासु भवति महादेवी महासुरी प्रकृतिसन्तो सर्वेषु गुणत्रयभाविनी कालरात्रि महारात्रि मोहरात्रिषु दारुणा त्वं सृष्टमिश्रितं अधिष्ठं बुद्धिर्बोधलक्षणाः लज्जापसि सातुशिष्टं शान्तिख्यान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी सखिनी तथा संघिनी साफिनी वानो भूसन्धि प्रगायुधा सौम्या सौमात्रशेषु सौम्यभ्य अतिसुन्दरी परापराणां परमा प्रदीपो परमेश्वरी तत्सो किञ्चित् कथितस्तु सत्सत्खिलात्मिके तैषो सर्वैषो दाशक्ति सा त्वं किंस्तुतवा तया तया जगत्सृष्टा जगत्पाठादिदो जगत् सोऽपि निद्राः सन्नीतो कष्टान् सोतु मेश्वर विष्णु शरीर ग्रहणमहा निशानैव च कार्तासि चतुस्त्वां को स्तोतुं शक्तिमान् भवेत् सा त्वमितं प्रावै स्वै रुदारे देवी संस्कृता मोयैतु दुरादर्शा वसो बटुकैधवो रोदन्तो जगत्स्वामी नेता मजितो लघु बोधन्तो क्रीडामश्वन्तिमेतो महासुरो ऋषिरुवाच एवं सुतात्रा देवी तामसे तत्रो वेदसा विष्णुपर्वतनठाविनीतं बटुकैधवो नटेशा नासिकाबाहु ऋषियेभ्यः सदोरसा निर्गमे दर्शने तस्थौ ब्रह्मण्यो
अव्यक्तजन्मना उतसौसो जगन्नाथस्तया मुक्तो जनार्दनो यकान्नवी सेना ततः सोदृशे चोटौ मधुकैजवौ दूरात्माना नावती विरजय पराक्रमो क्रोधरक्ते वनावर्तं ब्रह्मानुदिनचोद्यमो समुत्थाय तरस्थाभ्यां द्विजे भावान् हरि पंचवर्षसहस्राणि बाहुप्रणनो विभो तावत्यतिबलन्मत्तौ महामाया विमोहितो उटवन्तो वरन्माहौ ब्रीतामिति केशवं भवन्वासो भवितामद्य मे तुष्टौ मो विद्यावापि किमन्येनोपरिनात्रो यथावद्भिवृतं मम ऋषिर्वासो मनितभ्यामिति तराश्रमापोम्यं जगत् विलोक्यो तद्भ्यां गलितो भगवान् कमलेक्षणो प्रीतो शस्वयुद्धेन श्लाघस्तमितिरावयो आवां जहीनो जत्रोर्विषयेनो परिप्लुता ऋषिर्वाच तरितुक्त्या भगवत्या संसर्गदावृता चक्रे क्रीत्वा चक्रेण वैजिघ्ने जगने शीर्षितयः हेमेशा स्वन्पाद्यो ब्राह्मणा संस्कृता स्वयं रामेशा देव्यस्तु भूयो श्रीनुवरामि ते ओम श्रीमार्कण्डपुराणे सावर्णिके मनन्तरी देवी महात्म्ये मधुकैवबोध्य नजवारिशस्वजनेकै परिवारितो वीरालक्ष्मीदानञ्चो पञ्चाधर्मी साधुते युधे संयुगे तत्र रथानां परिवारितो अन्येषु तत्राजुषु रथानागा हैर्विदाः संयुषु संयुगे देव्या सोदत्रो महासुरा कोटिकोटि सहस्रेषु रथानां रथानां सहस्रेषु रथानां दन्तिनां तथा हयानां च विदा युद्धे तत्रावन्मयसासुरो त्वमरिभिपालेषु सखीभिर्मुषिता युषु संयुगे देव्या खड्गे परशुपतिः केचिच्चु इक्किपुः शक्तिः केचित् पाषाणशरापरे देवीं खड्गप्रहारेषु तेतां हन्तुं प्रक्रमुः सा देवी तरस्थानि सहस्रान्यस्त्राणि चण्डिका लीलैरोपनिषेदो द्विसहस्रास्त्रवर्षिणी अनायन्तानना देवी स्तूयमाना सुरशिवी मुमुषो असुदेषु सहस्रान्यस्त्राणि चेश्वरी चतुर्दो दुर्शतो देव्यावानकेसरी चराचरसुरैः सैन्येषु वनेशिवो हुतासनो निःश्वासान्मुषिदंशो युजमानारम्बिका त्वयैव सद्यो सम्भूता घना शतसहस्रश युजुषे परशुपाले विनिपालोपदिशे न्यासं सुरगणान् देवी शक्तिर्निहिता अवादयन्तः पटान् घनः शङ्खां श्रापरे मृदङ्गासु तदिव्यन्ये तस्मिन् युद्धमोत्सवे तरोदेवी त्रिशूलेन गदया सव्यभिः खड्गादिभिः सरसो निजगान् महासुरान् पाठयामासु तद्व्यन्यान् घण्टा संयोहितान् असुरान् भूमिपाशेन बद्धासन्नग्रसतो केचिदिवागिताराथे स्निग्धैर्पाठे श्रापरे विपोधितानि पाठेन गदया भूषिरति बेमुचो केचिद्विजरं मुशलेन वृता हताः किचनिवृता भूमौ भिन्ना सुरेण वैकसि निरन्तरा सर्वज्ञेन कृत्वा केचिदनाजिरे सेनानुकारेण प्राणान् मुमुषु स्थितसाधना केषाञ्चित् भावशून्ना ग्रीवाश्राङ्परे श्रीराङ्कि वेतो मन्यसां मन्ये मध्ये विदारिताः विष्णुबाहु जङ्गास्तपरे पेतुर्भ्यामासुरा एकबाहुकिचरणा केचिदिव्यादिराकृताः चिन्नेऽपि सैन्यशिरसु परिता पुनरुत्थिताः कवण्डाद्युदेव्या घृतपरमायुधा नन्दिशापरे युद्धे तुर्जालयस्थिता कवण्डाशिरशिरसु खड्गशक्ति अदृष्टिपाणयः तिसृतिशेष भाषण्यति मन्ये महासुराः परिदै रसनागशैरशेषो वसुन्धरा आगम्या सावो तत्राभूत् सोमारणा सुनितोगामानज्यो शरीशत्रो विशुशुभु मध्ये शाश्वमिन्यस्य बाणासुरवादनां खनिनो तन्महासैन्यम् असुराणां तथाम्बिका निन्ये खयं तथा बन्धि सिनचारुमयाचयं शोचो सिंहमानादं मुसृजन् दुटिकेसरः सदेभ्यो अमरादीनां वसूनीवो विचिन्नति दिव्यागणितैतत्रो कृतं युद्धं तरासुरे तेषां दुषदेव्या पुरुषसिंहसोदिभिः श्रीमार्कण्डपुराणे सावर्णिके मनन्तरे देवी महात्म्ये महिषासुरसैन्यवध ओं ऐं ह्रीं चामुण्डावित्ते सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते नमः। अथो तृतीयाध्याय ऋषिवाच ज्ञानव्यानन्तस्वर्गम् अवलोक्यमासुरो सेनांशुखिरो कोपाद्योद्धो मथाम्बिकां स्वदेवीं सर्वर्षेण गौरसो समरेश्वरो
तथा मेरुदीय सिंहं त्ववर्षेणो तोयडः तेषु शित्वा तरो देवी येयो सरोकरान् जगान् तुरगान् बाणे घण्टारन् चैव बाजिनां दिशेषु धनुसज्ज धनुषाति मिश्रितं दिव्यार्षु विगातेषु सिंहधन्नाराशुगै स्वजनजनाविरसु हतस्व हतसारथि अभ्यारावृतां देवीं खड्गचर्म धरुसुरा सिंहमाज खड्गेन तृष्णानमूर्धनि आजगान् विजयसद्यो देवी मरुति वेगवान् तैषा खड्गो भुजं प्राप्य भालप्रिनन्दनो ततो जग्राव शूलंसु कोपालोचनो निक्षेपो तो तदसजो घटकाल्यमासुरो जज्जलमानं तेजोभिः रविम्बाजाम्बरात् दृष्ट्वा तदा प्रशूलं देवी शूलमञ्चत तत्शूलं सदातेन नीतो शोचो महासुराः तरो तस्मिन् महाबीजो महिषेषु समुपतौ आजगामो गदारूढः चामरसिद्धसर्जनो सोऽपि शक्तिमोचाठो दिव्यारम्भिकादुतं हुङ्काराभियता भूमौ पाठयामासु निष्प्रभां भग्नां सतीं निवृत्तां दृष्ट्वा क्रोधो समन्विता तिक्षेपो चामरशूलं बाणे सर्वे शासिनः ततो सिंहो समुपद्यो गजं भान्तरस्थितः बाहुयुद्धेन युधे तेनो चैस्थितसारिणा युधानो परस्तस्थो तस्मान् नागान् महिञ्जजौ युधातेति संरब्धो प्रहारे रचिरारुणे तद्वेगात् समुपत्यो निवृत्तिषु मृगारिणा क्रप्रहारेणो श्रीश्यामसोऽपि सकृतम् उदग्रचोरणे देव्या शिलाप्रख्यातिविरतो धनुष्ठितरेशैव करालच्यो निपातितः देवीकृजागरापाने शून्यमास त्वद्दतं भास्कलं विनिपालेन बाणे साम्रं तथाण्डकम् उग्रैषामुग्रवीर्येषु तथैवशो महाहनुं त्रिनेत्रासु त्रिशूलेन जगान् परमेश्वरी विराले शाक्याकारात् पाठयामासो वै शिरः दुर्धरं दुर्मुखञ्चोभौ सैनिन्ये जमक्षयम् एवं संख्यमाने तु संयमैषासुरो मायसेनो स्वरूपेण त्रास्यामासो ताङ्गनान् काञ्चित्तुण्डप्रहारेण क्षुरक्षुपैः स्थापरान् लौदतार्चा सैन्यान् संयम्यञ्चो विदारितान् वेगेन काञ्चित् अपराह्नादेन भ्रमेण स निःश्वासान् भवनिनन्यान् पाठयामासो भूतले निपैत्यप्रधानेकम् अभ्याधावृशोऽसुरो सिंहं हन्तुं महादेव्या कुपचक्रे तरम्बिकां सूर्यगोपान् महावीर्यो खिलखिन्यमहितल सिंहभ्यां पर्वतानुचां चिक्षेपसो ननारस वेगभ्रमणविक्षुम्ना महितेषु विसृजति लाङ्गुलीयनादशाब्धि प्लावयामास सर्वतः दूरसिंहविनाचो खण्डखण्डं विदुर्घनाः श्वासान्नीलास्ताः सदसो निपेतु नवसो अचलाः इति क्रोधसमाधातु आप्तन्तं महासुरं दृष्ट्वा शासनिकाकोपं तमद्भरायोतराकरोत् साक्षिप्ता तैषु वैपासं तं भवन्धं महासुरं तत्याजमासंरूपं सोऽपि बद्धो मामिधे ततो सिंहो अभवत् सैजो जावतेषां विकासिरो सिनति तावपुरुषो प्रपानिलदिश्यत ततो यवासु पुरुषं देवी श्रीहेदोसाकै तं खरचर्मनाशाकं ततः सुबुन्मागज करेणेशमाशङ्गं तत्कर्षो जगदसो कलशश्रुत्करं देवी खड्गेनो निर्गन्ततः ततो माशूरो भूयो माशं वप्रसितो तथैव खोव्यामाशु त्रैलोक्यं शोचरासरं ततो क्रुद्धा जगन्माता चण्डिका पानमुत्तमं पवपून पुनश्चैव जासा विलोचनं नन्दो चासुरसोऽपि बलबीजामरं नट विषाणाभ्यञ्जतिक्षेपो चण्डिकां प्रतिभूषयान् छाचो तान् पैतांस्तेनो सुनयन्ति सरोकरे उवाच तमुरं धूत मुखरागा किलोख्यं श्रीदेव्युवाच गर्जगर्जो खटं मुरुः मधुचावद्व्यम्यहं मयाति अत्यत्रैव गजन्तासु देवताः ऋषिरुवाच हेमुक्तां समुत्पत्त्या सारुरातं मासुरं पादिनाक्रम्यकण्ठेषु शूलेनै नमतारयत् ततो सोऽपि पराक्रान्ता निजमुखस्तथा ततो अर्धनिष्कान्तो यवासि दिव्या विजयेन संवृतो अर्धनिष्कान्तो यवासो युधमानामासुरो तयामासिना देव्या सृजित्वा निपातित ततो हाकारो तत्सर्वं गजसैन्यं ननासत प्रसञ्जु परं जग्लु सकला देवतागणः तुष्टुपुष्टां सुरादेवीं सोदिव्यैर्मर्षिभिः जगुर्गन्धर्वपतयो नन्त्यो चापो सर्वगणाः
श्रीमार्ग पुराणे सावनिकमन्वन्तरे देवी मातृ महिषासुरमुख्य ओम ऐं ह्रीं चामुण्डाय सर्वमङ्गलमङ्गल्ये शिवे सारवार्थसाधिके शरण्यत्र्यम्बके गौरी नारायणी नमस्ते नमः ऐं ह्रीं चामुण्डाय अथो चतुर्थाध्याय ईश्वास सक्रादयो सुरगणा नियति अतिविरजे तस्मिन् दुरात्मनि सुराणां सुरारी बले सुदेव्या तां तुष्टुभूत् प्रणति नाम्ना शिरोसांसा बाबी व्रतपुर गमसावदेहा देव्याद्यातरं जगदान शक्त्या निशेषगणा शक्ति समूर्त्या ताममिकाखिलदीयमसुपूज्यां भक्त्या नतस्वविदादि शिवानिशा तैषा प्रामतलं भवानन्तु ब्रह्मार्षु नैवकुलञ्च बलञ्च शासनिका अखिल जगत् परिपालव्याय नाशसाहु महेश्वतीं करोतु जासि स्वयं सुदीनां भुवनेश्वरलक्ष्मी पापात्मनां हृदयां भुवनेषु बुद्धि श्रद्धाजनां कृज प्रवेशलज्जा तां त्वां नतस्व परिपालयो देवी स्वं किं वर्णयामो तव रूपमचिन्तयेतत् किञ्चाततिर्जा सुरलक्ष्यकारी भूरि किञ्चाभिषुचरितानि तवातिजानि सर्वदेव्या बलदेव गणाधिकेषु हेतु समस्त जगतां त्रिगुणापि दोषे नोद्जिज्ञासे योग्यासे हरिहरा देवी अव्यपारा सर्वस्याखिलमिदं जगदं सम्भूता मव्याकृता हि परमा प्रकृतिष्ठमज्जा जैसा समस्त शूरता समुद्रनेन तिथिं प्यान्ति सगलेषु कृष्ण देवी स्वासी वैपिति गणेशो योतेति हेतु सर्वसे तमतो ये वै गणेशराचो जा मुक्ति हेतु रविचिंतन महामृदाचो अभ्यस्य शून्यतेन्द्रिय तटसारे मोक्षार्थी भीर मुनि भीर रस समस्त दोषै विद्यासिता भगवती परमाहि देवी शब्दात्मका श्री मलविधान निधाय मुद्गीता रम्य पराठ पाठ वटां सामना देवी त्रयी भगवती भावनाय वर्तादि सर्वतां परमार्थ्यन्ते मेरासी देवी बीजाखिल ससारा दुर्गासी दुर्गो सागर नौरसंगा श्रीमजुकैवारी विवेक इतादिवासा गौरीतमेव शशिमौली कृतप्रतिष्ठा ईषत् शासमूलं परिपूर्ण चंद्रो बिंबानुकारी कर्मोत्तमकांतिकांतम अत्यद्भुतं प्रहितमाप्तारुषासी तहैवक्तं विवेक्यो सहसा महिषासुरेण निसारदेवी कुवितं कुटिलान कराल मध्य सुशांक मध्यसवि धनुसज्जा प्राणान्मोषोमेषु अतिविचित्रं कर्जिपिते हि कुपितान्तर्दर्शनेन देवी प्रसिद्ध परमाभूतो वायु सज्जो विनाशेषु कोप भवती कुलानि विज्ञानमेतन्नैवूर्धसमेतं नीतं बलं सुविपुलं महिषासुरैः ते सन्मतादनिपेषु धारणतेषां तेषां चिदांशिनोषोषीति धर्मवर्ग धन्यासुये नितावचिदारा तेषां सदाभ्युदयता भवति प्रसन्ना धर्मान् देवी सकलान् शैवकर्मा रमण्याति जो प्रजिनं सुकृति करोति सर्वं प्रयाति जो ततो भराति प्रसीदा लोकात्रेऽपि फलदा नो देवतेन दुर्गे स्वीतारसि भीतिमधे जन्तो स्वस्थैः स्वीता मतिमतीव भुवानराशि दलितदुःख भयहारिणि कातरण्य सर्वोपकरणाय उपकरणाय हरार्दचित्ता ये भी यतैजो जगदुपयि सुखं त्रैते कुर्वन्तु नाम नरकाचिरा पापं संग्रामी जुमरिगमिरीवं प्रयान्तु मत्तेति न मेषां भिन्सांसि देवी देशेवकिनो भवति प्रभुवति भस्म सर्वान् सुरान् सुजत्पैनोमि शस्त्रं लोकान् प्रयान्तु जीवो हि शस्त्रपूता इत्थं मतिर्भवति तेषापि तेषैर्मति साध्वी खड्गप्रभावनिघरसूरी सूर्णै शतोग्रै शूलाग्रकान्ति निविहेन दिशु सुराणां जन्नागता विलयमं सुमलिन्वखण्डो जज्ञानं तव विलोकितां तदेतत् दुर्विदितसमनं तव देवीशीलं रूपं त्रैतत् सिन्धमन्ये विरजन्तु हन्ति हरितदेव पराक्रमाणां वरिष्ठभिः प्रकृतैवोदयातेषं केनो वा भूतो येषु पराक्रमेषु रूपं च सर्वभयकारिति भूतृवृत्तो पित्ते कृपा समरसिंहसुता चोदिष्ट्वा तज्जैवी देवी वरदे भुवनत्रयेऽपि त्रैलोक्यम् अखिलं रिपुनाशनेन त्रातं त्वया सम्मोदिनीति हत्वा नीतादीवं रिपुगणा भयमाप्सुकास्तु मस्वाकन्मुण्डसुरार्भं नमस्ते सूर्येण पाहि नो देवी पाहि खड्गेन सम्मिके गण्डासनं नो पाहि सपज्जानि शनिरत्न प्रचारख्यवचाञ्च तनिके रक्षे दक्षिणे ब्राह्मणेनात्मसूरेषु उदेशान्तरेश्वरी
सौम्यानि जानि रूपाणि त्रिलोक्या विसन्ति ते जानि चतुर्भुराणि रूप घोराणि तैरख्यस्मंसरा भुवं खड्गशूलगदादीनि जानि शस्त्राणि ते अम्बिके करबल्लभसङ्गीनि तेजस्मान् जगत् सर्वतः अयं ऋषिर्वाच एवं सुता श्रीदेवी कुसुमयी नन्दलोचने हरिषा जगतां धात्री तथा गन्धानुलेपने भक्त्या समस्तै जसे धूपैषु धूपिता प्रवसार सुमुखी समस्तान् प्रान्तान् सुरान् दिव्यवासु गीतां तिषा सर्वे जलस्फुटैवान्वितं रम्येत तथैव शोपूजिता देवांशु भगवत्यागतं सर्वं लोकेश्वरविशेषे ददयन्नियतो शक्तिरस्माकं ईशासुरो दरिवापि पुरुष्पतु अस्माकमेश्वरी संस्थिता तं हिंसेता परमापद दशोमर्ता सवि देवी स्वां प्रशिष्टमलानने तैषो विकलजीविधै दरारादि सम्पदा बृहस्पत् प्रसन्नोतं विविधा सर्वदाम्बिके ऋषिवाच इति प्रसारिता देवी ज्योतिरात्मनो त्रिजुक्त्या भटकाले भवन्तर्हितानिको इत्येतत्कृतो भूपा सम्भूता सा तथा पुरा देवी देवशर्यभ्यो जगत्हितैषिणी पुनश्चोगव्यासा सम्भूता तथावत् बधादुषद्वल्लैत्यानां पराशुम्भनिशुम्भया दक्षिणासलोकानां देवानाम् उपकारिणी तस्मिन्नुमाख्यातं तथावत् कथयामि ते श्रीमार्कण्डपुराणे सामनिगमनन्तरे देवी महात्म्ये सत्रादिनाम तथाध्याये ॐ ऐं ह्रीं क्लीं चामुण्डारि सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। अथो पञ्चमोऽध्यायः ऋषिर्वाच पुरा सुमन्यम्बनिशुम्भभ्याम् अश्वभ्यां सैवेत्वरिकं जगृह्याचो गीतामरबलस्य तावश्रुतां तद्वधिकारं तरेन्द्रवं कौविरं सो दैन्यं चक्रादिवर्णेषु ताव पर्णजिन्दुचक्रसु वन्द्यकर्मसु ततो देवाभियुक्ता प्रसृज्यापराजिता गीताधिकारास्ति यशभ्यां सर्वे निराकृताः मासुरभ्यां तां देवीं संस्मृत्योपराजितां त्यस्माकं गुरुदत्तो जरासुरश्रुताखिला भोटानायशामि तत्क्षणात् परमापतो गीतामतिं देवा हिमन्तं जगत्स्वरूपं देवीं विष्णुमायां पृष्ठभू देवासु नमो देव्यै महादेव्यै शिवायै शरदं नमः नमो प्रकृते भद्राय नीता प्रणता स्वतां रुद्राय नमो नित्याय गौरीधात्रै नमो नमः ज्योत्स्नाय श्रीरूपिण्यै सुखाय शरदं नमः कल्याणे व्रताविद्यै सिद्ध्यै कुर्मो नमो नमः नरित्यै भूवृतां लक्ष्मी सर्वण्यैके नमो नमः दुर्गाय दुर्गापाराय साराय सर्वकारिण्यै ख्यात्यै तथैव कृष्णाय धूम्राय शतं नमः अतिसौम्यातिरुद्राय नटासस्यै नमो नमः नमो जगत्प्रतिष्ठाय दिव्यकृत्यै नमो नमः जा देवी सर्वभूतेषु विष्णुमायति शब्दिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु चेतनच्च विलीयते नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु सारूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु ख्यातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु ख्यातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः
जारे सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमो जारे सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः जादेवी सर्वभूतेषु भ्रांति रूपेण संस्थिता नमस्तस्यै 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 नमो नमो इंद्रियाणामरिषाति भूतानाम् अखिलेषु वा पुरुषरन्तस्य व्याप्तिद्यवै नमो नमः चित्तरूपेण जागृत सम्यक् व्याप्योषिता जगत् नमस्तस्यै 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 नमो नमो स्तुतासुरीपुरीमविद संशया तरा सूर्यन्देन दीने सेविता वृतसानो सुयेश्वरी सुवानि भजन्यभिः चापद जासमृतं च दुर्दतितापि नमामि अकस्माभिः सा सुरी नमस्ते जागेश्वतर्खे वहन्ति न सर्वावतो भक्तिमीनमूर्तिभिः ईश्वरवाच एवं सवारयुक्तानां देवानां तत्र पार्वती स्नातुजातो ये जानदेव्यानिपन्ननो सर्ववितान् सुरान् शुद्धुर्भवेभिः स्वीति यत्र का कोशात् देवी सम्भवा ब्रवीः शिवा स्तोत्रं ममेतत् क्रियते शुम्भदैत्या निराकृते देवै समेते समरेण शुम्भेनो पराजिते शरकोशात् दत्तै सा प्रवृत्ता निशिताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तैषां विनेतायां च कृष्णाभुत्सापि पार्वती कालकी समख्याता हिमाचलपिताश्रया ततो अम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददशोचन्दो मुण्डन्तो वृतो शुम्भो निशुम्भया ताभ्यां सख्यातातीवो सुमनोहर कैफस्यस्ति महाराजो भासन्ति हिमाचलं देवतादिगतिरूपं दृष्टं केनचित्तमं ज्ञातां कपिसु देवी विदन्ता सुरेश्वर श्रीरत्नवतिसार्पाङ्गी द्योत्यन्ति दिशतिशा साटिदिशदीय एतञ्जातां वान् द्रष्टुमर्हति जानि रत्नानि मनयो गुरस्वादीनि वैप्रभा तुल्यकेषु समस्तानि समृतं भान्ति गृहे ऐरावतो समाने तु रघुनन्दन पुरन्दरात् पार्वतीचायां तथैव शरीरं सभा हयो विमानं युक्त विमानात् इत्यङ्गने रत्नभूतव्यानि तदासि विरसद्भुतं निजिरेशमापद्मसमानि तु धनेश्वरात् किञ्जल्किनं तरुता भीमाला मम्लानपङ्गजां सत्तन्ति बाणमङ्गे कञ्चनस्राविति श्री तथायं सन्नपरयो पुरासि अप्सरापते मृत्युरुत्कण्डिरा नाम शक्तिशोटयारिता पार्श्वश्रीराजेषु भ्रातृस्तवो परिग्रहे निशुम्भस्तापि जातिं च समस्तात्सन्दासयो बन्धिरविद्युतेभ्यम् अग्निशिशु भाषसि एवं चेतन्द्रो रत्नानि समस्तानि जानिते श्रीरत्नमेषा कल्याणि त्वया कस्मान् न विद्यते निशिरुवासो निशमेदिवचो शुम्भा सोररातनमुण्डयो प्रेषामाशु दिव्यं द्यूतं दिव्यामासुरम् इति ऋतो भक्त्यासो सा गत्वा वसन्ममो धराचर्भ्ये सम्पृष्टा तथा कर्जं त्वया लघु नो तत्रो गत्वा दत्तस्य शैलो अतिशोभने सा देवी तां ततो प्राहुश्लख्या मुद्रा गिरा दूतवाच देवी देवेश्वरो शुम्भश्चैलोक्यो परमेश्वरः दूतों पृष्ठतेनो तत्सकाशमिहासनिमागता अभ्याता ज्ञा सर्वासु जोषराज जीवजोनिषु निष्ठाखिल दैत्यारीषु द्रावशिंशोत् ममोत्रलोक्य अखिलं मम देवावशानुगा तथा भागानहं स्वप्रश्नानुपासि पृथक् पृथक् त्रैलोक्यरत्नानि ममो वैषण्यशेषतः तथैव रत्नानि अधीत्वा देवेन्द्रवाहनं क्षीरोन्मथुर्भूतं मथुरत्नं ममामरे उचे सर्वसङ्ख्यन्तं तन्नप्रत्यो समर्पितं जानि सन्यानि देवेषु बन्धुषु रगेषु रत्नभूतानि भूतानि तानि मध्येव शोभने श्रीरत्नवतीनां वा देवी लोके मन्यामि वयं स्वातमसम्मानुगासो जतो रत्नभुजो वयं मां वामांसं वापिनि सुमुर्विक्रमं वैष्णं सुतरापाङ्गि रत्नभूतासि वै यतः परमेश्वर्यमतुलं प्रविशमर्परिभ्राट् एतद्बुद्ध्या समालोक्यो मन्त्रग्रां व्रज ऋषिरुवाच इत्युक्त्वा सातरा देवी गम्भीरन्तो स्मिराजगो दुर्गा भगवती भद्रा जेतं धरति जगत् दिव्यवासु सदिमुतं त्वया नत्रो मिथ्या किञ्चिदेवोदितं प्रलयक्याधिपति शुम्भो स्मृतावेतादिशा किं तत्रो जत्प्रतिज्ञातं मिथ्या तत्कीर्ति कथं सुरताम् अल्पबुद्धिस्त्वात् प्रतिज्ञा जागृता पुरा जो मां देति संग्रामे जो मे भवति जपोहति सोमे भजलोके सोमे भर्ता भविष्यति त्रागसु सुम्भत्रो निशुम्भो वा महासुरो मागिता बलिकरीनाथ पानगृह्णातु मे लघो दुटुवाच वृतासिमयं त्वं देवी त्वं ब्रूहि माग्रतो
त्रैलोक्य को पुमांसी तग्रे सुमभया ऐसापि देवचानां सर्वदेवा नो वैयुधीते सन्नि सम्मुखी देवी किं गुणोस्ति त्रिका इंद्रज्ञा सकला देवा सुदेशां नो संयुगे सुम्भादीनां कथं देशां स्ति प्रेषसि सन्मुखं सा त्वङ्गस्वमयि भोक्ता परं सुमनि सुम्भया केशाकर्षणनिर्वृता गौरवामागमिष्यति द्यव्योवाच एव च बलि शुम्भो निशुम्भचातिवीर्यवान् किं करोमि प्रतिज्ञामि धनालोचिता पुराः सोटुंगस्वमयि भोक्ता तेज सर्वं मादितो तरा चक्षा सुरेन्द्रायु सासो जुक्तं करोति तत् श्रीमार्कण्डेयपुराणे सावर्णिकमनन्तरे देवी महात्म्ये दिव्याद्भुतसंवादो ओणं हिंसामण्डलस्य सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्यत्र्यम्बके गौरी नारायणी नमस्ते नमः। अथो षष्ठाध्याय ऋषिर्वास इत्याकर्णवशो देव्या सुदुतो अमरसपुरितो समासु यथा किमते राजायो विस्तरात् तैषो दूतैषो तद्वाक्यम् आकर्णसुरात् ततः शुक्रुजो प्रावदत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनासु त्वं सैन्यं परिवारितो तमानय बलादशां केशाकर्षणविह्वलां तं परित्राणतो क्वचित् यदि भूतिष्ठेति अपरे सुहन्तव्यामरो वापि दैक्षो गन्धर्व एव ऋषिर्वाच तेन ज्ञप्तरो शीघ्रं सुदैत्यो धूम्रलोचनं भीतो स्रष्टासहस्राणां सुराणां परतं दिजौ सोदृष्ट्वा तां तरो देवी द्विनाचलसंहितां जगादस्य व्याहीति मूलं सुमनिशुम्भया नो च पितज्ञा भवति मद्भर्तारो विदिशति तथो बलम्यामागोषो केशाकर्षणविह्वलां दव्युवाचो दैत्यशरीरेणोपरीतो बलवान् बलसंवृतो बलानेसि मामेवो तरूपं ते करोम्यहं ऋषिवाच इत्युक्तो स्ववेदामानसो धूम्रलोचनं हुङ्काराभितो तं भस्मोतं चकाराम्बिका ततः अथोकृता महासैन्यं असुराननुरम्बिका बभर्षु शाकेस्तीक्ष्णैः शक्तैः परस्वरैः तरुर्दूतशतोपात् कृतवानारं सुवीरं पुपाठ सुसेनायां सिंहो दिव्यासो वाहन काञ्चित्करप्रहारेणो दैत्यानाशेन चापरान् आक्रान्ता साधिरन्यान् जगानो सुमासुरान् केशाञ्च पाठयामासो नखैकोष्ठानि केसरी तथा तलप्रहारेणो शिरां स्वीकृतवान् पृथक् विष्णवाहु शिरसो कृतस्तेन धरापरे पपुषो रुदिरं कोष्ठात् अन्येषां धूतिकेसरः खनेनो तद्बलं सर्वं क्षयनीतं महात्मना तेनो केशिना देव्या वायिनादि कोपिना शूरातमसरं देव्या नीतं धूम्रलोचनं बलं चोखेतं कृष्ण देवी केसरिनादतो चुबुर्दैत्याधिपति शुम्भप्रसीताधर अज्ञापयामासो सोतन्दो चन्दो महासुरो ये चन्दो हे मुण्डो बलैर्बहुभिर्परिवारितो तत्रो गच्छतो गत्वा सा समानीतां लघु केशे स्वाकृशापद्धावो दिवो संशोषुति तरासामसाज्यो सर्वैः शूरो निह्नतां दैशातां दुस्तायां सिंहेषु विनिपातिते शीघ्रमेतां बद्ध्वागृतामठाम्बिकां श्रीमार्कण्डेयपुराणे सावर्णिकमनन्तरे देवी महात्म्ये सम्मनिस्मसेनानि धूम्रलोचनमोक्ष्य अयं हिंसामण्डालिके सर्वमङ्गलमङ्गले शिवे सार्वार्थसारे शरण्यत्र्यम्बके गौरी नारायण्यं सूर्य नमः ऋषिवाच अज्ञप्तासुरदैत्या चरमुण्डो पुरोगमा तदनु गोलोपेता चरुङ्गो युधा देवी सुन्दासां व्यवसितां सिंहस्वपरि शैलेन्द्र सिंहेमति काञ्चने ते दृष्ट्वा तां समादातुं मुनिर्युक्ता अग्रस्ता चाभरा सिद्धिर्दासन्ये तत्समीपगाः तरोगोपं सगारोचे रम्यका ताण्डीं प्रति कोपेना च श्रीवर्णन् पवित्रा ब्रूति कुटिलाटे शालराटफलकाद्रुतं कालिकरालबदना विनिष्कण्ठा शिवासिनी मिश्रखट्वाङ्गधरा नरमालाभूषणा दिव्यसर्वतरिधाना सुष्मांसाति भैरवा अति विस्तारवदना जीवालनभीषणा निमग्नानयना नाराप्रीतिमुखा सा वेगेन परिता पुघाटयन्ती मासुरान् ततो सैन्ये तत्तु सुरादीनां भवितद्बलं मैगितो तद्बलं पार्श्विग्राङ्कुश ग्राही जोड घण्टा समन्विता समायारी हस्ते तु मुखेन सिंहवारणा
तनिपो जोटं तुर्गे संसारनाशा निक्षिप्यो भक्ति दशनै दर्भत्या ती बख्यम एकं तग्राव निकिसेषु ग्रीव्यामाठो चापरान वादिना क्रमे सैवन्या मूर्छनां पोठेत् तन्मुक्तानि तु शस्त्राणि मास्त्राणि धरासुरे मुखेन चक्रावरुषा दशनैर्मृत्यन्यपि बलिनां तर्बलं शूरं तर्बलं सर्वम् असुराणां भाटपणां ममतावके सैन्यान् अन्यञ्च तार तथा नशनान्यता केचित् खट्वाङ्गतारिता जगुविनाशमशूरा दन्तग्रभीयत तथा क्षणेव तद्बलं सर्वम् असुराणां निपातितं दृष्ट्वा चण्डो विरुद्धावो तां कालीमतिभीषणं सर्वर्षै भीमै मखिं तां महासुरो छादयमासु चक्रेषु मुन्नुखितैः सशस तानि चक्राण्यकानि विषमानानि तन्मुखं बभूवान्तर्हिता स्वानि सुबहुनि घनोदरं तरोसावादगनाथो भीमं भैरवनादिनि कालिकरालवक्त्रान्त दुर्शनो दशनोज्जला मुठा सोमासिंहं देवी चन्द्रमठावतो मृतोदशकेशेषु शिरस्येनाशिनाशनन् ततो मुण्डो अविधावत्वां दृष्ट्वा चण्डं निपातितं ततः विपाट्य भूमौ सा खड्गाभीतनुषा उटिशेषं ततो सैन्यं दृष्ट्वा चण्डं निपातितं मुन्नन्तु सुमयाबीजं ईशु भीजे भयातुरं ये सन्देशु कालीषु गृहीत्वा मुनिमेव च प्राहुपसन्दट्टहास विष्णुवित्यो चण्डिकां मया तवात्रोपरितो तन्मुण्डौ महासुरं युद्धयज्ञे स्वयं शुम्भं यशुम्भज्जो हनिशसि ऋषिर्वाचु अहिंसां दावि तवानीतौ चतुरो दृष्ट्वा तन्मुण्डौ महासुरो उपासकालीं कल्याणी लेशं तनिकावश जस्मात् चण्डं च मुण्डं च गृहीत्वा तमुपागता चामुनिलोके ख्याता देवी भविष्यसि श्रीमार्गपुराणे सावनिकमनन्ति देवीमात्मे चण्डमुण्डमुख्या अयं हिंसामुण्डाविति सर्वमङ्गलमङ्गल्ये शिवे सार्वार्थसाधिके शरण्यत्र्यम्बके गौरी नारायणी नमः नमः। अष्टमध्याय ऋषिवासो चण्डेषु नीते दैत्ये मुण्डेषु विनिपातिते बहुलेषु सैन्येषु कीर्तेषु सुरेश्वर तरुकोपान् महाराज चेतासु प्रावान् उद्योग सर्वज्ञानां दैत्यानामधिपेशा यजो सर्वदेशा दृष्ट्वा गोसजिराधा कम्बूनां सजिति सबलैर्वृता कोटिविद्यानि प्रदत्त असुराणां सुरा अकुलानि वै तदं कुलानि धूम्राणां विसन्ताः ममज्ञा कालकादृता मूर्जा कालकीया श्रापरा युद्धा शब्दानि जन्तु अज्ञया त्वरिता मम इत्यासुरपति शुम्भो भैरवशासनो निजगामासैन्य सस्यैर्भौभिर्विद आतं चनिका दृष्ट्वा तत्सैन्यमतिभीषणं दर्शने पुर्यामाशु धरणीकनन्तरं तरुसिंहो महानादमतीव कृतवान् निपो घण्टासनेनो तन्नादा अम्बिका नो विहय धनुजासि घण्टानां शब्दा प्रीतिमुखा नियादे विष्णैकाले यज्ञे विशारितानना तनिधानोपसृष्टो दैत्यानां सदृशं देवी सहसा काली सर्वशै परिवारिता एतस्मिन्नन्तरे भूपो विनाशासुरविषां भवायामर्सिंहानाम् अतिवृत्य बलान्विता ब्रह्मेश गुह विष्णूनां तेन्द्रेषु शक्तयो शरीरेभ्यो निष्कन्तु तद्रूपै तनिकां ददु जैष्वदेवेषु तद्रूपं यथा भूष्णवाहनं तद्वदेव देहि तत्शक्ति असुरान् जुजुमाजो हंसुदिव्यानाग्रे सखसूत्रकमण्डलम् आटा ब्रह्मणो शक्ति ब्रह्माणि साविदीयते माश्रीविशारूढा त्रिशूलभरधारिणी मायवल्या प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिरहस्तासु मयूरबलवाहना जुद्धुवाजो दैत्या नमिका भूरूपिणी तथैव वैष्णवीशक्ति गौरवपरिसंस्कृता संगचर्कदा संगो खड्गहस्ताद्योपादजौ यज्ञवरामतुलं रूपं च विवृतो हरे सखिसविजौ तत्र वाराहिं विवृतितनं नारसिंहे निसिंहैश्च विवृति निसंसरिसंवपु प्राप्ता तत्र सुराखेप कीर्तिनक्षत्रसंहति वज्रहस्ता तथैवोग्नि गजराजोपरिस्थिता प्राप्ता सैन्याना तत्राशक्रुस्त्रीवशा ततोपरि विजस्ता गिरीशानो देवशक्तिभिः अन्यन्तामुसला शीघ्रं मम प्रीत्यावसन्निका
ततो देव शरीरभ्यो विनिष्कंटाति भीषणा जनिका शक्ति नेतुभ्या शिव शरणादिनी सा चाउ दुर्मतिल हमसा पराजिता दुर्तंग भगवन पर्सन सुंबया गुरु शुंबनि शुंबच्चो दानवावति गर्भितो जे सैन्या दानवा तत्रो दिग्धायु संवसिता प्रलयचाव्यतो लवता देवा सन्तुर्हविर्भुजः जूयं प्रातपातालं यदि जीवितो म्यसतः बलाबलेत् पदथो यद्भवन्तो मुज्जुलकाङ्क्षिन तदागसतो दिप्यन्तो मस्सिवापीतेन वो दतो नियुतो दौत्येनो तया दिव्या शिव स्वयं युरिति लोकेऽस्मिन् ततो साक्षातिमागता ते विश्रुतावसो दिव्या सर्वख्यातं महासुरा अमरसा पुरिता जग्नु जतो कैत्या निशिता ततो प्रथममेवाग्रे शरीरस्ति व्यसिवि बुरुषुतामसस्त्वां देवी अमरार्य शाश्वतान् वैतान् बालान् श्रुतकृपरसरान् त्रिषेदो लीलो धातो धनुमुक्तै अमेषुभि तैषा ग्रदस्ता काली शूलपाटु विदारितान् कट्टाङ्गप्रोपो कीटांसारि विचरि कुर्वृत्तरा कौन्दर्यलाखेपो हठविदान सुव्यसो ब्राह्मणचक्रो शक्तिं दीनो स्वधावति माश्री त्रिशूलेनो धराचक्रेण वैष्णवी दैत्यान् जघान् कौमार धराशक्त्यादिकोमा अंजकुशपाठेनो सरसो दानवा पीतुपिधाविदां पृथ्वां रुजिरव प्रश्नो तुण्डविहारबीजं स दंशाकरक्षरुषो बरामूर्त्या निपतं चक्रेषु तगेषु विदारिता नखैर्विदारितां सैन्यान् वैजयन्ति मासुरान् नारसिंहि सदा राजो नादा पुनर्दिगम्बरा दन्दते हासे सुरा विदूषिता पीतपृथ्व्यां पुरितांशु सातरा तांस्तां जो खादाथो सातराः इति मातिगनं क्रुद्धं वर्धन्तं महासुरं दृष्ट्वाभ्युपाये विविधै निःसुदेवारि सैन्यका पलायन् परान् दृष्ट्वा दैत्यान् मातिगणनितान् युद्धनिवासो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दु जरा भूमौ परदेशो शय्यतो समुत्पतति जिन्या सर्वाणि महासुरा विदेशो गदापानि निशक्त्या महासुरो तरुचन्दी सुबद्धेनो रक्तबीजो मतार्यत् कुलीसेनादिशासु तेषु सुषाव सुनीतं समुद्रस्सु ततो बाधा अजोरः तद्युपासर पराक्रमान् जाम्बप्रदेशेषु शिराद्भक्तबिन्दव तावन्तो पुरुषा जाता सद्बीजो परिक्रमा तेषापि तत्र पुरुषार्थ समवा संवातिभिरत्तुभ्या सहस्रशस्त्रा पाटा गति भूषणं पुनः भजपाठेन खितमेषु शिरोजता भवावृतं पुरुषासुतो जाता सससु वैष्णवी समरे सैन्यं सकेनाभिधान हो गदया तारामासु अंदी तमसरेश्वरं वैष्णवी चक्राभिनिर्वेशो रीयसावो समवै सससु व्याप्तं तप्रमाणैः मासुरै शक्त्या जगान् कौमारी भारायसु राशिना माहेश्वरी त्रिशूलेनो रतिबीजो मतार्यत् स्वचापि गदया दैत्या सर्वायवाहन पृथक् मातृकोपसमाविष्टो त्रिबीजो महासुरा तैषादेशो बहुधा शक्ति शूलादिवीर्भुवि पपाटजो वै रक्तो भस्तेना सरसो असुरा तैषत् असुरासरी असुरा सिक् सम्भूतै असुरै सकलं जगत् व्यक्तमास्ततो दिव्या भयमा जग्नुरुतमं तान् विसन्नान् सुरादेशा तनिका प्रावसतरा वाजकालिं चामुण्डे विस्तरं वदनं कुरु मत्सम्भूतान् रक्तबिन्दुन् महासुरान् रक्तबिन्दोपरि सोटं भक्त्यनानेतो भीगितो वेख्यन्दितरुरणे तरुपन्नान् महासुरान् येमेवो ख्यङ्दित्यो खिन्युक्तो गमिष्यति भक्त्या भक्ष्य मानास्त्वया चोग्रा नो स्वोत्पश्यन्ति सा परि इत्युक्त्वा तरो देवी शूलेनाभिजगानतं मुखेन कालचक्रिये रक्तबीजे शोणितं ततो सावगानाथो गदया तत्र सन्निकां नो तैषा वेदनाचक्रे गदापाठो अल्पिकामपि तैषा तेषु दयातु गोषु साव शोणितं दर्शतो सद्भक्तेनो चामुण्डा सम्प्रतिशति मुखे समगतादेश्या रथपाठान् महासुरान् तान् तथा गाठादु चामुण्डपौ तैः शोणितं देवी शूलेन बद्धेन बाणेर्सेवी निर्विशिबिता जगानतिविदं तं चामुण्डा अपीति शोणितं
रूपाटो मयि पृष्ठे सत्संगसमाहत निर्तञ्चो महीपालोति बीजमासुरो तरसी अर्षमतुलभुवापुशीर्षानिपो तेषामातिगनो जातो नटासिंहरन्दतो श्रीमार्गपुराणे साम्निकमनन्ते देवी महात्म्ये रक्तिबीजमोक्ष्य सर्वमङ्गलमङ्गल्ये शिवे सार्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्ते नमः। अयं ह्रीं चामुण्डा विचिन्नवमध्यायो राजोवासो विचित्रमिदख्यातं भवान् भवतामो दिव्याचरमात्मं रतिबीजोपरासितं विशेषाम्यहं सूतु रतिबीजे निपातिते चकारो शुम्भोजत्कर्मो निशिम्बचातिकोपन ऋषिवासो चकारकोपतलं रतिबीजो निपातिते शुम्भासुरो निहिंसच्चु हतिस्वचाविचाहवे हन्यमानमासन्यं विलोक्यामसमुद्भम् अभ्यादावनि शुम्भोथु मुखियासु सेनया दशगतसापृशे पार्श्वस्यो महासुरा संधिस्तैव पुटा क्रुद्धा हन्तुं देवीमुपादिजौ आजगाव महाविरजा शुम्भोऽपि सबलपीठो नियन्तं तनिकाकोपात् पीतामुद्दंसु मातृभिः तरुजुटमतिवासि दिव्या स्मृतिशुम्भया सर्वर्षमति बोग्रं विगुरिभो वर्षत ईशदावृता सश्वेष्टभ्यां तनिका सरोकरि तारमासु सङ्ग्रेषु शस्त्रौघैरव्यस्रौ निशुम्भो निशितं खड्गं सर्वसादासु प्रभाम् आटार्यन्मूर्ध्नि सिंहं दिव्या भानुमुत्तमं तार्टेवाने देवी क्षीरसेनासिमुत्तमं विस्मयशासु दिशेदो कर्मोत्सप्यज्य तङ्गकं सिन्यचरमणि खड्गेषु शक्तिं सिगेवसोऽसुरा तामत्पैशो दिदाचक्रे चक्रनामिकानगतां कोपद्नाथ निशुम्भोतो शूलं जग्राहो दानवा आटमुषिपातेनु देवी तच्चैवसुर्नेन अविद्यातो गदां सोऽपि सिखेव चन्द्रकां प्रति सापि दिव्यातिशूलेनो भिन्ना भस्मतमागता तरुपरशुहस्तं तमायान्तं देवीपुङ्गमम् आच्युदेवी बाणो भैरपातले भूतले तस्मन्निधे भूमौ निशुम्भे भीम्यक्रमे प्रातः संक्लुप्तं प्रतिरौ हन्तुमम्बिकां षोडशश्च तथात्युच्चै गृहीत परमायुधै भुजै रष्टाभिरतुल्यै व्याप्याशेषं बभूव नभः तमायान्तं समालोक्यो देवी शङ्खमुवादय ज्यासतं चापि धनुष तकाराति दूषं पुनरामासु कुवो निषण्डा घण्टासेनेषु संस्कृते दैत्यानां तेजोवद्विदायिना ततो सिंहो महानादे जाजीतो भो महामदे पूर्यामासु गगनं ज्ञां तथोपदिशो दिशा प्रकारसम्पत्यो गगनं स्नाम अतार्य कराभ्यां तनिदानिनो प्रक्षणास्ते तिरोहिता अततास शिवं शिवति सकारहो तैः शब्देषु रस्तेषु शुम्भो कोपं परं जजौ दूरात्मं तिष्ठति व्यारहारां विजयाजरा ततो दैत्यभीतं देवीराकाशो संस्थितैः रम्यनागिरजाशक्ति ज्वालाति भीषणा आयन्ति वनिको उत्कूटाभा सा निरस्ता मोहुल्कया सिंहनादीनो शुम्भैषो व्याप्तं लोकत्यान्तरं निर्घाटानि सुनो घोरे जितवानो न बनीपते सुमुक्ताञ्जरान् देवी शुम्भस्तर्पिताञ्जरान् तिषेदो स्वशरीरुग्धै सरस्वतो सशसा त्रोशासनिका गुद्धा श्रीनाब्जगानतं सोतराभियतो भूमुमुषितो निपातः ततो निसिंह सम्प्राप्यो चेतनामातकार्मुका आजगान् सै देवी कालीं केशेनं तथा पुनः वाहुनाशं धनुजस्वरा तक्रायुधेनो दीजे सार्यामासनिकां ततो भगवती क्रुद्धा दुर्गा दुर्गाटिनाशिनी तिषेदतान् चक्राणि स्वशरै सायकसन्तान् ततो निशुम्भवेगेन गदामादायो तन्दिकाम् अव्याराधपैहन्तुं तदिसेना समावृता तेषावृते यवासु गदां जिषेरुसन्दिका खड्गेन सुधारेण शूलं समाददे शूलसं समायान्तं निशुम्भो अमरार्दनं निदिव्यादशूलेन भेगाविधेनो चण्डिका विघ्नेश्वरचक्रेण रियानि सीतो अपरा महाबलो महाबीजो महातिशेषि पुरुषोदन तेषु निष्कामतो देवी प्रेषो शृणभट्टतो यशेदो खड्गेन ततो सावरपतद्भुवि ततो सिंहजखादोग्रदंस्ता खिन्नसुरोधरान् सुरां काले सीदति तथा परान् कौमारशक्तिनिर्भिन्ना केशिनेश्वर महासुरा ब्रह्मानिमतपूयेनु त्वयेनान्ये निराकृता महाश्री शूल्येनु महाश्री माहेश्वरी त्रिशूल्येनु भिन्ना पीठुसरापरे बाराचनघातेनु कीर्तिचूर्णीकृता भुवि
खंड खंडन चक्रेण वैष्णवा दानवा कृता बज्रेन संधि हस्ताग्रवीतेन परे केचि दिने सुरसुराकु केचि नष्टमाहवात् भक्ता चापर्य काली श्रुति मृगाधिपै श्री मार्कंड पुराणे सावनिकमनंतरी देवी महात्म्य सुमनि शुंभा मुख्य ओम चामुंडाय सर्वमंगल मंगली शिवे सार्वत सारे सन्निधि गुरु नारायण विस्तृते नमः। दशम अध्याय अयनि चामुंडाय से ऋषिवाच निष्मं निसंगिता प्रार्थन प्राण समितं हन्यमानं वृंचैव शुंभो कुलबलिजो बलाबले दुष्टेषमांदुरी कर्मा भव अनासां बलमासुति जातिमानिनि दिव्यवाचो यकैवां जगत्यो द्वितीया कामा परा पश्यतां श्रीमद्देव विसन्तो मद्भूतया ततो समस्मा दिव्या ब्रह्माणि प्रमुखालयं ततो तैस्या देवस्थानुदग्नो रेकैवासु श्राम्बिका दिव्यवाचो अहं विमुत्या भूविजीवो रूपजराश्रिता तं संहितमैकैवो त्यस्तम्याजो चिरो भव अहिंसां ततो प्रोबब्रीते दुर्डं दिव्यास्मैषो भय पैषणां सर्वदेवानां शरणांचो दारुणं सर्वश्रेष्ठैः शास्त्रैः दारुणैः तेर्युद्धमुद्भूयो सर्वलोको भयङ्करं दिव्यनस्तानि सशो मूषे जनथाम्बिका वंशोटानि दैत्येन्द्र सर्पघाटकर्कर्तिभिः मुक्तानि तीर्थस्थानि दिव्यानि परमेश्वरी धमशूले वग्रैः हुंकारो शरणादिभिः ओम ततो सरस्वती देवी मसाधारसोऽसुरा सावित्रकुपिता देवी धनुषि शेरुते शुभि सिने धनुषि चंद्रा सा सती मठारदे शिशेरुदेवी चक्रेण तामशोकर्षितां ततो खड्गमुपादायो सरसन्दृशो भानुवत् अभ्यधरा देवी दैत्यानामदेश्वरो तेषा प्रतयवा सुखरन्ति शिरुसन्धिका धनुमुक्तैस्तैः बाणैः सर्वोत्सारका करामलं हठाशुस्वरा दैत्या सिंहजन्ना विशार्थी जग्रामुद्गरं घोरम् अम्बिका निरञ्जत ऋषेरा प्रदर्शयिषु मुद्गरं निस्तैसरे सापि दिव्या स्वत्रापि धावत्ता मुष्टिमुद्यम्य भगवान् सुमुष्टिं पाठयामासु हृदये तेजपुङ्गवान् देवस्तं चापि सा देवी तलेनो रैश्वतार्य तलप्रहारा भीयतो निपातो महितले सोदजराज सहसा पुनरेवोत्थित उत्पत्यो सुप्रगिद्वेषै देवीं नमाश्रित तत्रापि सा निराधारा हृदयतेनो सन्धिका जङ्खेतरा दैत्या नमिका च परस्परं तकृतो प्रथमं विश्वं मुनि विस्मयकारकं ततो निधंसुचिरं पीत्वा तेनामिकासो उत्पत्यो भ्रामयामासु श्रीकेवो धरणीतले स्वक्षिप्तो धरणीं प्राप्यो मुष्टिमध्ये व्यगितो अभ्याराब्दुष्टाया दुष्टात्मा सन्धिका निजनिश्चया तमायान्तं ततो देवी सर्वदैत्य धनेश्वरं निकटां पाठयामासो भीत्वा शूलेन वगिषि सुकटासु पाठोद्भ्यां देवी शूलाग्रविक्षत चालयन् सकलां पृथ्वीं सब्धिदीपां स्वपर्वतां ततो प्रसन्नमखिलं हरे तस्मिन् ध्यात्मनि जगत्सस्तुमतिबापो निर्मलञ्चा भवन्दभा उत्पाटमेघा शुल्का जे प्रागां शक्ति समं जजो सहितो मार्गवाहिन्या सरासं तत्रोपादिते तरुदेवगणाः सर्वे हर्षनिर्वृणमानसः भूभूर्नियते तस्मिन् गन्धर्वा लितं जगो आवादयं सदैवन्ये नन्दु शापो सर्वगणाः बभूः पुण्यसथा बाटः सुप्रभुद्दिवाकरः जद्लुचाग्नयो सन्ता सदादिजनितस्वनः श्रीमार्कण्डपुराणे सावनिकमनन्तरे देवी महात्म्ये ओम अयं चामुंडाय सर्वमंगलमंगले शिवे सार्वार्थसाधिके शरण्यत्र्यंबके गौरी नारायण नमस्ते नमः। अथो एकादशाध्यायो अयं चामुंडाय श्रीशिवाच दिव्याति तत्रो महासुरेन्द्र चंद्रा बंदीपुरागमस्ता कैत्यानि तुष्टुरिशिलंबा भक्तास्तु श्वेतास्ति विकासिता सा देवी प्रपन्नार्ति हरे प्रसीदो मातृ जगतोऽखिलेश्वर प्रसीद विश्वेश्वरी पाय विश्वं तमेश्वरी देवी चराचरस्य आधारभूता जगत समेका मयि स्वरूपेण तज्जलसितासि अपां सर्वस्थितया तैत दैत्यजते कृष्ण बलंगिपति त्वं वैष्णवी शक्ति अनंत गिरिजा विश्वेश्व बीजं परमासिमाया सन्मोहितं देवी संसमेत त्वं वै प्रसन्ना भुवि मुक्ति हेतु विद्या समशास्त्रवा देवी भेदा
स्त्रिया समसा सकला जगत्सु त्वयिकया पूरीत मम्बयैतत् काते स्तुति स्तव्या परापरोक्ति सर्वभूताधरा देवी सर्वमूर्ति प्रदायिनी त्वं स्तुता स्तुतये का वा भवन्तो परमतयो सर्वेषु बुद्धिरूपे धनेषु हृदि संहिते स्वर्गा अपवर्गदे देवी नारायणी नमस्ते कलाकसारिरूपेण परिणामप्रदायिनी विश्वेषु प्रदौ शक्ते नारायणी नमस्ते सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्ते सृष्टिस्थितिविनाशान शक्तिभूते सनातनी गुणश्री गुणमये नारायणी नमस्ते शरणागति नट परित्रापरायणे सर्वेशक्ति हरिदेवी नारायणी नमस्ते हंसयुक्त विमानस्थित ब्रह्माणी रूपधारिणी कौसम्बिके देवी नारायणी नमस्ते त्रिशूलतले चंद्रायतले माँ वृषवाहिनी माहेश्वरी स्वरूपेण नारायणी नमस्ते मयूरकुटवृते माँ शक्ति धरेनगे कौमारी रूपसंस्थाने नारायणी नमस्ते संगचक्रगदाधर गदासंग गृहीत परमायुधे प्रसिद्धो वैष्णवी रूपे नारायणी नमस्ते गृहीतोग्र महाचक्रे दंशोद्धीत वसुंधरे बरारूपिणी शिवे नारायणी नमस्ते नृसिंहरूपेण रेणु हंतुं दैत्यान्तोद्यमे त्रोलक्या प्राणसहिते नारायणी नमस्ते कीर्तिनी महाबद्धे सहस्रनयनोज्जले वृत्तप्राणहरे चंद्री नारायणी नमस्ते शिवज्योतिस्वरूपेण हृदय महाबले घोररूपे महारावे नारायणी नमस्ते दंष्ट्राकरालवदने शिरोमालाविभूषणे चामुण्डे मयूरधरे नारायणी नमस्ते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्पेश्वरे ध्रुवे महारात्रि महाविद्ये नारायणी नमस्ते मेघे सरस्वती भू बरे भूति बभ्रजितामसि नियते त्वं प्रसीदे से नारायणी नमस्ते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभ्यस्त्रायि नो देवी दुर्गे देवी नमस्ते इतते वदनं संयम लोचनत्रयभूषणं पातु नो सर्वभूतेभ्यो श्रापेभ्यो भूतेभ्यो कैत्यानि नमस्ते ज्वालाकरालमत्योग्रामशेषा सुरशूदनं त्रिशूलं पातु नो देवी भीते भद्रकाली नमस्ते हिनसिद्धरिते दांसे सुनिनापुरुजा जगत् सुघंटा पातु नो देवी पापेभ्यो अनुसुतानि वो असुरां सिग्वसा पंकज असितस्ते करोज्जल शुभाय खड्गभूतुं चंडिके त्वां नटावयं रोगान् शेषान् नपुंसि तुष्टारुषारुकामान् सकलान् मनुष्ठान् तमसितानां मोहिवन्नराणां तमसिता ध्यासितां प्रयन्ति एतद्गीतं यत्कथनं त्वयज्ञो धर्मनिशां देवी मासुराणां रूपैः अनेकैः बोधातुं मूर्तिं कृतं विकेतत् प्रकृतिकन्या विद्यासु शास्त्रेषु विवेकदीपे सज्जेषु वाक्येषु शोकाचरण्या ममत गर्ते अतिमान्धकारे विभ्रामयो ते अतीव विश्वं रक्षांसि जत्रो विशांशनागा दत्तारयो देशुबलानि जत्रो दावानलो दत्तो चरणानि मध्ये तत्रो स्थित्वा त्वं परिभासि विश्वं विषसहितं परिभासि विश्वं विषात्मका धारति विश्वं विषवन्द्या भवन्ति विषसया जेतयि भक्तिनम्रा देवी प्रसिद्धो परिपालयो नोरि भीति नित्यं यशा सुरवधात् अधुनैव सद्य पापानि सर्वजान्तो समुनयासु उत्पादपाकजनिदांशो मोहोपसर्गान् प्रदान प्रसीदो त्वं देवी विश्वार्तिहारिणी त्रैलोक्या वासनामिद्ये लोकानां व्रजा भव देव्योवाच वरदां सुरगणा वरं जं मनुष्यसदो तं विनिध्य प्रशामि जगतामुपकारणं देव्योवाच सर्वारः प्रशमनं त्रैलोक्यस्याखिलेश्वरी हिमेव त्यागर्जम् अस्मद्भिः विनाशनं देव्योवाच भविष्यदेवन्तर्यप्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भो चैव्यन्या बुट्परिशीते महासुरौ नन्दगोपगृहजाता दशोदा कर्मसमवा तदसौ नागयिनी विन्ध्याचलनिवासिनी पुनरप्रियरौद्रेण रूपेणो श्रीवितले अतिर्यो हनिष्यामि विवितांशो दानवान् भक्ष्यायन्तानुग्रान् विवितान् महासुरान् रक्तादन्ता विशन्ति धार्मिकुसुपमा
ततो मां देवता सर्गे मर्त्यलोकेषु मानवाः सुबन्तो व्याहरन्ति सततं भूयिषु सुलभार्षिक्या मनावन्था मनम्बसि मुनिभिः संयुता भूमो संविसैन्ययोनिजा ततो सतेनेत्राणां निरीक्षामि जन्मनिं किति सन्ति मनुजा सतामि गिते मां ततः ततोऽपि अखिलं लोकमात्मध्ये सम्भवै भविष्यामि भरिष्यामि सुरालोका भविष्ये प्राणधारकै शाकम्भरीविख्यातं तराजस्यम्यं भुवि तत्रैव भरिष्यामि दुर्गमैक्यमासुरं दुर्गादेवीति विख्यातं तमे नामो भविष्यति पुनश्चोदरा भीमं रूपं कृत्वा हिमाचले रक्ष्यांसि खेष्यामि मुनिना त्राणकारणात् तरामामुनयो सर्वे सृजन्त्या नम्रमूर्तयो भीमादेवीति विख्यातं तमे नाम भविष्यति ददारुणाख्यैस्त्रैलोक्यो महाभारतां करिष्यति तरां ब्राह्मणं रूपं कृत्वा सख्ये सपदं त्वल्लोकेषु हितार्थाय वरिष्यामासुरं ब्राह्मणिज मां लोका सरासरि सर्वथा इत्थं जरा बारहा दानवोत्था भविष्यति तरा परिजाम्यं करिष्याम्यति संख्यं श्रीमार्कण्डेयपुराणे श्रावणिकमनन्तरि देवी महात्म्यं दिव्यास्तुति अयं ह्रीं चामुण्डा इति सर्वमङ्गलमङ्गली शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्ते द्वादशाध्याय दिव्योवाच ये विस्तविषमानितं श्रीश्रेजो समाहित तेषां सकलां बाधां समेष्याम्य संशयं मधुकैतं च नाशं च महिषासुरचेषितं महिषासुरघातनं कृतिष्यामि ये तद्व्यं सुमुनिशुम्भया असम्यां च तद्वेषां निर्म्यां च चेतसो स्वस्यामि सर्वगतेषु भक्त्या ममो महात्म्यमुत्तमं नो तेषां दुष्टं किञ्चित् दुष्टिरोत्थानो शापदो भविष्यामि नो दरिद्रं नो चैवयोजनं सकृतो नो भयं तेषु देशुतो वो नो वाराजतो नो ससायतो योगात्कराज समविष्यति तस्मान्मेतन्महात्मं प्रतिदिव्यं समाहिते श्रुतिभ्यां च भक्त्या परं स्रष्टानिहितम् उत्सर्गानाशंसु महामारिषन् भवान् तथातिनोत्पातं महात्मं समयन् मम दत्तैजत्परिते सम्यं नित्यमातरे मम सदा नो तद्व्याख्यामि सन्ध्यं तत्र निशितं बलिप्रदाने पूजायाम् अङ्गीकार्यमहोत्सवे सर्वं भवेत् सर्वं जानता वापि बलिपूजां तथा कृतां प्रतिशिष्यामि अहं तीत्वा बलिहोमं तथा कृतं सर्वकाले महापूज्या कृतिदासो वार्षिकी तैषां महात्म्यं श्रुता भवति समन्वितो सर्वार्हा विधिमुक्तो धनुधान्यसुतान्वितो मनुष्यप्रसादेन भविष्यति न संशयः श्रुतावचन महात्म्यं तराचपतियो शुभा पराक्रमयुद्धेषु जाते निर्भयोपमान् विभो संख्यं जानति कल्याणेषु पूज्यते न निजेषु कुलं पुंसां महात्म्यं नमोऽस्म्यतां शान्तिकर्माणि कर्मणि सर्वत्र तरा दुःस्वप्नदर्शने ग्रपीराशोग्रासु महात्म्यं शृण्वन् मम उपसर्गाः समादन्ति ग्रपीरासु दारुणा दुःस्वप्नसु निर्दिशं शुभस्वप्नं वापजाते बालराभूतानां बालानां सलिकारकं सङ्घातविहितेषु नीनां मैत्री करुणमाकारणं दुर्विधशमनं जेषासानां बलहानिकरं परं यक्षुपुटविशासानां पतनादेव नाशनं सर्वमेतं महात्म्यं मम सन्धिकारकं पशुपुष्पार्घधूपैषु घनदीपेशोत्तमै विप्राणां भोजने होमै मोक्षिणीरण्यसम् अन्येषु विजयी भोगै प्रदानै वत्सरेषु पीति मे कृतेस्मिन् शोकृत सरितेषु ते श्रुतङ्गरति पापानि तरायुज्यं पृच्छति रक्षां करोति भूतेभ्यो जन्मनां कृतनं मम युद्धे चतं जन्मे दृष्टं दैत्यानिबर्हणं तस्मिन् श्रुते विधिकृतं भयं पुंसां ददाति यस्माभिस्तु जान्तो ब्रह्मशिविकृता ब्राह्मणसु व्यवस्थास्तु प्रसन्ति शुभाङ्मतिम् अरण्ये प्रान्तरे वापि दावाग्नि परिवारित दशुभिर्भावृतो शून्ये गीतो वापि शत्रुभिः सिंहप्रज्ञानजातो वा वने वा वनस्थिभिः रज्ञाकृतेन वा ज्ञप्तो वधोपि वा अगणितो वा वातेन स्थितो पोते महान्नवे पदस्वापि शस्त्रेषु सङ्ग्रामे विशुदारुणे सर्वारासु घोरासु वीरनैर्भितोऽपि वा स्मरन्ममितचरितं नरोमुचिते सङ्कटा नरोप्रावा संज्ञा देशो वीर्णेश्वरा
दुरादेव पलायन्ते स्मृतचरितं मम ऋषिर्वाच दृष्ट्वा सा भगवती चन्द्रिकावर्तनविक्रमा विश्रामयो देवानां तन्त्रीभाण्डो गदीयत तेऽपि श्रुता निरन्तङ्का स्वादकारां यथा पुरा जयभागा गुरो सर्वे तब्रुविनिहतारयो दैत्यासु दिव्या नेते शुम्भे जीवितो विधि जगद्विध्वंसिनी तस्मिन् भोग्रे तुलविक्रमे निस्मेष महावीर्ये शेषा पातालमाजौ एवं भवती देवी सा नीति पुनः पुनः शम्भो कुरुते भूपो जगतो प्रपालयन् तेजन्मोदि देवी संशैवी संप्रसूयते सा जातका विज्ञानं तु सारिध्यं परिसति प्राप्तं दैतत् व्याप्तं दैतत् सकलं ब्रह्माण्डं मुनिजस्वरो महाकाल्या महाकाले महामारी स्वरूपया शैवकाले महामारी शैवस्थितिः भवत्यजा स्थितिं करोति भूतानां शैवकाले सनातने भवकालिनीनां शैवलेऽस्मिन् वृद्धिः प्रदागृहे शैवाभाव तथा लक्ष्मी विनाशायोपजायते च्युता समिता पुष्पैः धूपगन्धादिविशता द्राडिवितं पुत्रां सुमतिं धर्मिता शुभां श्रीमार्कण्डपुराणे श्रावणमन्त्रे देवमाहात्म्ये शुम्भ निशुम्भ वध समाप्त ओम ह्रीं चामुण्डाविते सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके गौरी नारायणी नमस्ते नमो ह्रीं चामुण्डाविशत्योदशध्यायो हरिश्रीवासो इति कथं भूपो देवी महात्म्यमुत्तमम् एवं प्रावासादिविजयं धरते जगत् विद्याधर्मप्रीति भवद्विस्मया त्यातं शिवचन्द्रो तदिवान्येकिन मोच्यन्ते मोहताशैव मोहविष्णुसा परे तामपि महाराजो शरणं परमेश्वरम् आराधिता शिवनीनां भूषणोपरिगता मर्कनुवाच इति शुवचो श्रुता श्रुतो सुनराधिपो प्रणिपत्य महाभागं तं संस्कृतव्रतं निर्विन्नोतिमतेनो राज्यापहरणेषु जगामो सजसवशेषोषु सोचो विश्व महामुनि वैश्व महात्मुनि संदर्शनार्थमम्बाया नदी पुलिनाम संस्थिता सोचो वैश्वस्तवस्तेऽपि देवी सुक्तं परं जपं तौ तस्मिन् पुलिने देव्या कृता मूर्ति महिमे अन्नाचोकृता पुष्पधूपा अग्नितर्पणे निराहारा जटाहारो तन्मनस्को समाहितौ धरतुषो बलिञ्चैवो निर्गात्रासुखितम् एवं समारोह अपि श्रीमात्मनो परिदोषा जगद्धात्री प्रतिक्षण प्राहो चंडिका दिव्यवासो दं प्रसिद्धि त्वया भूवो त्वया शुक्रनंदनो मर्त्यसत् प्रवृतां सर्वं परिदोषा दरामि तत् मार्कण्डोवाच ततो बभ्रे निपं राज्यम् अबिभ्यं सन जन्मनि अत्रो चैवो निजं राज्यं सकुबलं बलात् सोऽपि वैशा सतो ज्ञानं बभ्रे निर्जुनमानस मृतिमिति प्रज्ञो संविकारकं दिव्योवाच स्वल्पीरहो अभिनिर्वृते स्वराज्यं प्राप सदेवान् हत्वारि पुरुषस्तवो तत्रो तव तत् भविष्यति मृतञ्चो भूयो सम्प्राप्यो जन्मविवादिशतो सा मृगुन् नाम भवान् भविष्यति वैशवर्योतयादत्यो बलोस्मतो विवाञ्छित तं प्रसाम संसिद्ध्यै तव ज्ञानं प्रविशति मार्कण्डोवाच ईदत्वातिरो देवी राविशम्बरं भूपान्ते हितासज्जो भक्त्या तभ्यामविश्रुता एवं दिव्यापरं लब्धा सुरसोखितशव सुजा जन्म समासज्जो सावनिमनुका भविता मनो एवं लब्धापरं लब्धा सुसुखितशवा सुजा समासज्जो सावनिमनुका मनो ओम श्रीमार्कण्डपुराणे सावनिकमनन्तरे देवीमाहात्म्यं समाप्तम् ओम तत्सत् ओम ह्रीं चामुण्डाविते सर्वमंगलमंगले शिवे सार्वार्थसाधके शरण्ये गौरी नारायणी नमस्ते ओम जरेक्षरं परिभ्रष्टं मात्रा भवेत् क्षन्तुर्मर्षि तद्देवी कैशन स्थितं मनः जलत्रपाठे जगन्निके मया विसर्ग विन्द अक्षरहीनमितं तदस्सु सम्पूर्णतं प्रसादतो सङ्कल्पसिद्धिसुषविजातं जन्मात्रा बिंदु बिंदु द्वितीय परपर जन्मवर्णादिहीनं भक्त्या प्रसवानुक्रीवं प्रसवकृति वशात् अव्यक्तमपितमम्ब मोहाज्ञानत्वावृतं परिदं साम्प्रतं ते सर्वेस्मिन् स सर्वं संगमस्तां भगवती वरदे तवसारा प्रसिद्धो भवत्यम्बो प्रसिद्धो भक्तवत्सले प्रसादं कुरु मे देवी दुर्गे देवी नमस्ते जैसार्थे तविदं स्तोत्रं तेविदं शङ्करप्रिये जैषो तैस्वदेशो देशो शांतिर्भवतु सर्वदा ओम तत्सत् देवी सूक्तम्
आमित्यस्तेषु सुप्तेषु भागं गृह्णीति सत्य सुखात्मको सर्वगतो परमात्मा देवतदीयाया जगति स्थितानां तिष्ठुप् छन्द श्री जगन्नाम्बा प्रीतर्षि स्वदेशी पाठान्ति विनियोगः। ॐ अहं रुद्रे वीर्वसुभित्तरामि अमादित्यैरूतविशदेवै अहं मित्रावरुणो भाविवर्मि अहमिन्द्राणि अहं मिशनो भा अहं सोममानसं विवर्मि अहं तुष्टारो मूटोपूष्णं भगम् अहं ददामि द्रविणं हविष्पति सुप्रज्ञो जजामानाय सुन्नति अहं राष्ट्री संगमनि वसूनां श्रीविदुषी प्रथमा जज्ञानां तामा देवा विदधु पुरुत्रा भुजसात्रां भुजा वेशन्तिं मयासो अन्नमत्ति जो विवसति जं प्राणिजो इंष्णोटुक्तम् अमन्तवो मां तो उपोखियन्ति श्रुति सूत सज्जवन्ति वदामि अहमेवो शिविदं वदामि दुष्टं देवीभिरुतमानुषेभिः जं कामयतं तमुग्रं कृणोमि तं ब्रह्माण्डं सिन्तं स्मेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्भिः सर्वे हन्तवाउ अहं जनायो समुद्रं कृणोमि अहं द्यावा पृथिवी आवेश अहं शुभि पितरमे समुद्धन्मो जोनिरक्षन्तो समुद्रे तरो बीतेश्री भुनार्विश्वा ऊतामुं द्यां वस्मोको शिशामि अहमेव वाठो इव पुरमिमा रहमाना भुनार्विश्वा परो दीवा परो येन पृथिवी तावती मीना सम्भवो ॐ तत्सत् ऋग्वेदोक्तं दिवसितं समाप्तम् ॐ यं ह्रीं चामुण्डादित्य सर्वमङ्गलमङ्गल्ये शिवे सार्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्ते नमः। अयं ह्रीं चामुण्डादित्य अयं ह्रीं चामुण्डादित्य अयं ह्रीं चामुण्डादित्य अयं चामुण्डादित्य अयं ह्रीं चामुण्डादित्य सर्वमङ्गलमङ्गल्ये शिवे सार्वसाधिके शरण्ये त्र्यम्बके गौरी नारायणी।